सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनं वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः सपूजिता सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विशुद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहारं स्तोत्रं तीव्रदारिद्र्यनाशनं एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यो दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। श्री सुब्रह्मण्य भुजङ्गम् सदा बालरूपापि वेघ्नात्रिहन्त्रि महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदे द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं। मनोहारिदेहं महच्चित्तगेहम्। महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव। इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धेस्तरङ्गालयं यान्ति तुङ्गा तथैवापदः सन्निधौ सेवतां मे। इतीवोर्मिपङ्क्ते नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम्। गिरौ मन्निवासे नरायेधिरूढा तदा पर्वते राजते तेधिरूढाः। इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले। गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे। समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे। मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमाना वणत्किङ्किणी मेखला शोभमाना। लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना। पुलिन्देशकन्याघना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम्। नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विशत्कालदण्डान्। हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा षण्मृगाङ्काय दिश्यो समुद्यन्त एव स्थिताश्चेत् समन्तात्। सदा पूर्णबिम्बा कळङ्कैश्च हीना तदा त्वन्मुखाना ब्रुवे स्कन्दसाम्यम्। स्फुरन्मन्दहासैः सहंसानि चञ्च कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि। सुधास्यन्दिबिम्बाधराणि ससूनु तवालोकये षण्मुखाम्भोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिशो द्वादशस्वीक्षणेषु। मयीषत्कटाक्षसकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः। सुताङ्गोद्भवो मेऽसि जीवेति षट्था जपन्मन्त्रमीशो मुदा जेघ्रतेयान्। जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। लसत्करश्रीलसद्गण्डभागः। कटौ पीतवासा करे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः। इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात्। समुत्पत्यतातं श्रयन्तं कुमारं हराश्लेष्टगात्रं भजे बालमूर्तिम्। कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ। पुलिन्दान् पजाकान्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम्। प्रशान्तेन्द्रिये नष्टसङ्घे विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे। प्रयाणोन्मुखे मय्यनाथे तदानीं त्रुतं मे दयालो भवाग्रे गुहत्वम्। कृतान्तस्य दोतेषु चण्डेषु कोपादहक्षेन्धिभिन्धेति मान्तचयत्सु। मयूरं समारोह्य माभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम्। प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम्। न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रस्य दैत्यः। ममान्तहृदिस्थं मनक्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे। भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम्। अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः। पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते। दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम्। करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा। मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदा सन्ति सर्वत्र देवाः। नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने। कलत्रं सुताबन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः। यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार। मृगाः पक्षिणो दंशकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे। भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल। जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ। अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश। नमः। नमश्चागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। भुजङ्गाख्यवृत्तेन क्लप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायुज्यमन्ते नरः सः। इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीसुब्रह्मण्यभुजङ्गम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नतासुभासुनाशकं नमामि तं विनायकम्। न ते तरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहम् प्रजल्पति प्रभातकि हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। इति श्रीमत्शङ्कराचार्यकृत श्रीगणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्। श्वेतप्रकाश विनायक श्वेतप्रकाश भक्तपालक पापविनाश भक्तपालक पापविनाश विनायक श्वेतप्रकाश विनायक श्वेतप्रकाश। सर्वोपास्या शाश्वतुडा करुणालवाल गजकर्णा सर्वोपास्या शाश्वतुडा करुणालवाल गजकर्णा मक्कुवतोने मृक्केदनु ग्रक्कुन ब्रोवर गणेश्वरा मक्कुवतोने प्रोक्केदनु ग्रक्कुन ब्रोवर गणेश्वरा विनायक श्वेतप्रकाश भक्तपालक पापविनाश विनायक श्वेतप्रकाश। शंकरतनया चतुर्भुजा कुमुदविलोल गुरुदेवा शंकरतनया चतुर्भुजा कुमुदविलोल गुरुदेवा विद्यादायक विघ्नेश्वरा प्रणवाकारा द्वैमातुरा विद्यादायक विघ्नेश्वरा प्रणवाकारा द्वैमातुरा विनायक श्वेतप्रकाश विनायक श्वेतप्रकाश भक्तपालक पापविनाश भक्तपालक पापविनाश विनायक श्वेतप्रकाश विनायक श्वेतप्रकाश। शिवयोस्तनुजायास्तु श्रितमन्दारशाखिने शिखिवर्यतुरङ्गाय सुब्रह्मण्याय मङ्गलम् भक्ताभीष्टप्रदायास्तु भवरोगविनाशिने। राज। वरदहस्ताया कुमारायास्तु मङ्गलम्। मुक्ताहारलसत्कण्ठराजये मुक्तिदायिने देवसेना समेताया दैवतायास्तु मङ्गलम्। कनकाम्बरसंशोभीकटये कलिहारिणे कमलापतिवन्द्याय कार्तिकेयाय मङ्गलम्। शरकाननजाताय शूराय शुभदायिने शीतभानुसमास्याय शरण्यायास्तु मङ्गलम्। मङ्गलाष्टकमेतद्ये महासेनस्य मानवाः पठन्ति प्रत्यहं भक्त्या प्राप्नुयुस्ते परां श्रियम्। इति श्रीसुब्रह्मण्यमङ्गलाष्टकम्। स्कन्द उवाच। योगेश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानीः पामे शङ्करसम्भवः। गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारेरुमापुत्रः क्रौञ्चारिश्च षडाननः। शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः। शरजन्मा गणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः। 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यं श्रीमत्कार्तिकेयस्तोत्रम्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीदाय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुसुण्डाग्रात् क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टा पापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनने मङ्गलं विघ्नराजाय विघहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्न निवृत्तये। इति श्रीगणेश मङ्गलाष्टकं सम्पूर्णम्। गजानाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। गणाध्यक्षाय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। विघ्नराजाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। विनायकाय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। द्वैमातुराय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। सुमुखाय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। कृतिने नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। सुप्रदीपाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। सुखनिधये नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। सुखनिधये नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। सुराध्यक्षाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। सुरारिघ्नाय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। महागणपतये नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। मान्याय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। महाकालाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। महाबलाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। हेरंबाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। लंबाजठराय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। अश्वग्रीवाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। महोदराय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। मदोत्कटाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। महावीराय नमः श्रीगणनाथ श्रीगणनायक शिरसा नमामि। मंत्रिणे नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। प्रमदाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। प्रथमाय नमः श्रीगणनाथ विघ्नविनायक मनसा स्मरामि। प्राज्ञाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। विघ्नहन्त्रे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विश्वनेत्रे नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। विराट्पतये नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। श्रीपतये नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। वाक्पतये नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। शृङ्गारिणे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। आश्रितवत्सलाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। वत्सलाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। आश्रित नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। शिवप्रियाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। शीघ्रकारिणे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। शाश्वताय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। बलाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। बलोदिताय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। भवात्मजाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। पुराणपुरुषाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। उष्णे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। अग्रगण्याय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। अग्रपूज्याय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। अग्रगामिने नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। मन्त्रकृते नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। सर्वाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। सर्वोपास्याय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। सर्वकर्ते नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। सर्वनेत्रे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। सर्वसिद्धिप्रदाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। सर्वसिद्धय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। पञ्चहस्ताय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। पार्वतीनन्द नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। प्रभवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। कुमारगुरवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। अक्षोभ्याय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। प्रमोदाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। मोदकप्रियाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। कान्तिमते नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। धृतिमते नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। कामिने नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। कपित्तवनप्रियाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। ब्रह्मचारिणे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। ब्रह्मरूपिणे नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। विष्णवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विष्णुप्रियाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। भक्तजीविताय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। जितमन्मथाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। ध्यायसे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। यक्षसेविताय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। किन्ने कुबेरसेविताय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। गंगासुताय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। गणाधीशाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। गंभीर निनदाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। वटवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। अभीष्टवरदायिने नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। ज्योतिषे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। भक्तनदय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। भावगम्याय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। मंगलप्रदाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। अव्यक्ताय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। पराक्रमाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। सत्यधर्मिणे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। सखये नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। महेशाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। दिव्यांगाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। सहिष्णवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघातकारिणे नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। विश्वकृसे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विश्वरक्षाकृते नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। कल्याणगुरवे नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। उन्मत्तवेषाय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। अपराजिते नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। समस्त जगदाधाराय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। विघ्नविनायक मनसा स्मरामि। ऐश्वर्यप्रदाय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। श्री विघ्नेश्वराय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। श्री विघ्नेश्वराय नमः श्रीगणनाथ। विघ्नविनायक मनसा स्मरामि। श्री विघ्नेश्वराय नमः श्रीगणनाथ। श्रीगणनायक शिरसा नमामि। विघ्नविनायक मनसा स्मरामि। श्रीगणनायक शिरसा नमामि। विघ्नविनायक मनसा स्मरामि। श्रीकार्तिकेयाष्टोत्तरशतनामस्तोत्रम्। शक्तिहस्तं विरूपाक्षं शिखिवाहं षडाननं दारुणं रिपुरोगघ्नं भावये कुक्कुटध्वजम्। इति ध्यानम्। स्कन्दो गुहः षण्मुखश्च फालनेत्रसुतप्रभुः पिङ्गळः कृत्तिकासूनुः शिखिवाहो द्विषड्भुजः द्विषण्नेत्रशक्तिधरः पिशितास प्रभञ्जनः तारकासुरसंहारी रक्षोबलविमर्दनः मत्तः प्रमत्त उन्मत्तः सुरसैन्यसुरक्षकः देवसेनापतिः प्राज्ञ कृपालुर्भक्तवत्सलः उमासुतशक्तिधरः कुमारः क्रौञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तमूर्तिरक्षोभ्य पार्वती प्रियनन्दनः गङ्गासुतशरोद्भूत आहोत पावकात्मजः जृम्भ प्रजृम्भ उज्जृम्भः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णप्रतिभासः। बृहस्पतेरहस्पतिः अग्निगर्भः समीगर्भो विश्वरेतासुरारिः हरिद्वर्णः शुभकरो पटुश्च वटुवेषभृत् पोषागभस्तिर्गहन चन्द्रवर्णकलाधरः मायाधरो महामायी कैवल्यः शङ्करात्मजः विश्वयोनिरमेयात्मा तेजोनिधिरणामयः परमेष्ठी परब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्या भर्ता च महासारस्वतावृतः आश्रितोऽखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिरानन्द शिखण्डीकृतकेतनः दम्भः परमडम्भश्च महाडम्भो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो मृतप्राण प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तश्यामगणोऽपि च सुब्रह्मण्यो गुहप्रीतो ब्रह्मण्यो ब्राह्मणप्रियः वंशवृद्धिकरो वेदो वेद्योक्षयफलप्रदः। इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। रणक्षुद्रघण्टानिनादाभिरामम् चलत्ताण्डवोद्दण्डवत्पद्मतालम् लसत्तुन्दिलाङ्गोपरिव्यालहारम् गणाधीशमीशानसूनुं तमीडे ध्वनिध्वंसवीणालयोल्लासिवक्त्रम् स्फुरच्छुण्डदण्डोल्लसद्बीजपूरम् गलद्धर्पसौगन्ध्यलोलालिमालम् गणाधीशमीशानसूनुं तमीडे प्रकाशज्जपारक्तरत्नप्रसूना प्रबालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तम् गणाधीशमीशानसूनुं तमीडे विचित्रास्फुरद्रत्नमालाकिरीटम् किरीटोल्लसच्चन्द्ररेखाविभूषम् विभूषैकभूषं भवध्वंसहेतुं गणाधीशमीशानसूनुं तमीडे बुधं चद्भुजावल्लरीदृश्यमूलो उच्चलद्भ्रूलता विभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरैः सेव्यमानम् गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवर्त्यै गणाधीशमीशानसूनुं तमीडे। यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परं पारमोङ्कारमाम्नाय गर्भं वदन्ति प्रगल्भं पुराणं तमीडे। चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्ते च हर्ते च तुभ्यं नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीज प्रसीदेश सूनो। इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान्। गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभौ दुर्लभं किं प्रसन्ने। इति श्रीमत्शङ्कराचार्यकृत श्रीगणेशभुजङ्गम्। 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 शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोदामोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीरुर्मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शालकः संमितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपते भुवनपते भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिकृणिः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तिसिन्धुसलिलपूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीपादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तः हृत् दुःस्वप्नः हृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः। चित्राङ्कश्यामदशनो फालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गजपतिध्वजी। देवदेवस्मरप्राणदीपको वायुकीलकः। विपश्चित्वरदो नादो नादभिन्नबलाहकः। वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः। शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूस्वध्वनीभवः। यज्ञकायो महानादो गिरिभस्मा शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ब्रह्माण्डकुम्भश्चिद्व्योमफालः सत्यशिरोरुरः। जगज्जन्मलयोन्मेषनिमेषोऽज्ञर्कसोमदृक्। गिरीन्द्रैकरदो धर्माधर्मोष्ठः सामबृंहितः। ग्रहक्षदसनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः। भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठो नवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्गः शैलोरुट्टस्रजानुकः। पाताळजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः। सद्भक्तध्याननिगडः पूजावारी निवारितः। प्रतापी कश्यपसुतो गणपोविष्टपीबली। यशस्वी धार्मिकस्वोजा प्रथमः प्रथमेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्यानित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः। लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः। उन्नतप्रपदो गूढगुल्फः संवृत्तपाष्णिकः। पीनजङ्घश्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्ष्योदराबन्धः सर्पराजोत्तरेयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेत। चण्डचामरवीजितः सर्वावयवसम्पूर्णसर्वलक्षणलक्षितः सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदैककरस्साङ्गे बीजापूरे गदाधरः इक्षुचापधरः चक्रपाणिः सरोजभृत् पाली धृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुक्तरायुधः पूर्णपात्रे कम्बुधरो विधृतालिसमुद्गकः मातुलुङ्गधरश्चोतकलिकाभृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेशपूर्वाङ्गो दक्षिणो मा महेश्वरः महीवराहवामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितसमृद्धश्रीवृद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्री कृत्तदौर्मुख्यदुर्मुखः विज्ञसम्पल्लवोपज्ञसेवो निद्रमदद्रवः विज्ञकृन्निघ्नचरणो द्राविडी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुन्धरा मदोन्नद्धमहाशङ्खनिधिप्रभुः नमद्वसुमती मौलिमहापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमोत्था देवेन्द्रशिखा पवननन्दनः अग्रप्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित् ऐरावतादिसर्वाशावारणावरणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जयपरिवारो विजया विजयावहः अजिताच्युतपादाब्जो नित्या नित्यावतंसितः विलासिनी कृतोल्लासः सौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी कामनः काममालिनी केळिलालितः सरस्वत्याश्रयो गौरी नन्दनश्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणस्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम् अप्रतत्योक्षयो जय्यो नाधारो नामयो मलः अमोघ। सिद्धिरद्वैतमघोरो प्रमिताननः अनाकारोऽब्धिभूम्यग्निबलज्ञो व्यक्तलक्षणः आधारपीठाधार आधाराधेयवर्जितः आखुकेतनाशापूरक आखुमहारथः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इध्मप्रिय इडाभाग इडाधामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुतयेतिह ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः उपेन्द्र उडुभृन्मौलिरुण्डेरकबलिप्रियः उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः ऋग्यजुःसामसम्भूतिर्वृद्धिसिद्धिप्रवर्तकः रुचिचित्तैकसुलभः ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखाचानां लूता विस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौद्धत्यधुर्य औन्नत्यनिस्वनः अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषाम् असमस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गखातान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः घण्टाघर्करिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरसहृच्चण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्तामणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोल्लसत्तानझङ्कारिभ्रमराकुलः टङ्कारस्फारसम्रावष्टङ्कारिमणिनूपुरः ठद्वयी पल्लवान्तस्थः सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डोडाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रम। लता लग्नद्विपघटो देवार्थनृगजाकृतिः। धनधान्यपतिधन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदं। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतः प्रणतात्तिनिवारणः। फलहस्तः फणिपतिः भेत्कारः फाणितप्रियः। बाणाचिताङ्घ्रियुगलो बालकेलिकुतूहली। ब्रह्म ब्रह्माचितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः। सप्तब्रह्मसमप्राप्य शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखे। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हुतप्रियो हर्षो हृल्लेखामन्त्रमध्यगः। क्षेत्राधिपक्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः। धर्मप्रदोत्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारसमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परक्षणः। घटीमुहूर्तं प्रहरो दिवानक्तमहर्निशम्। पक्ष। पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कविज्जीवो बुधो भौमः शशिरविः। कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भोरापोऽग्निर्मरुद्व्योमाहं कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्रः ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातं जलं योगः पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं। वैखानसं भागवतं सात्वतं पाञ्चरात्रकं। शैवं पाशुपतं कालामुखं भैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदः सद्व्यक्तमव्यक्तं सचेतनमचेतनं। बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषड्वौषड्वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः। एक एकाक्षराधारः एकाक्षरपरायणः। एकाग्रधीरेकवीरः एकानेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः। त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः एकादशादिभिरुद्रस्तुत एकादशाक्षरः द्वादशोत्तण्डदोत्तण्डो द्वादशान्तनिकेतनः त्रयोदशाभिदाभिन्न विश्वे देवाधिदैवतं चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः साम पञ्चदश पञ्चदशी सीतांशु निर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधेशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्कलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तेशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रेतश्चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकासः कोटिचन्द्रांशुनिर्मलः शिवाभवाध्युष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः इति वैनायकं नाम्नां सहस्रमिदमीरितम्। इदं ब्राह्मे मुहूर्ते वै यः पठेत् प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं। दैन्यं धर्मशीलता जगत्संयमनं विश्वसंवादो वादपाटवं सभा पाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवत्ससम् औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्याभिवृद्धिश्च सत्कृतस्य जपात् भवेत्। वश्यं चतुर्विधं नृणां जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थं सदा सस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षो रगभयापहम् साम्राज्यसुखदं चैव समस्तरिपुमर्दनं समस्तकलहध्वंसी दग्धबीजप्ररोहणं दुःखप्रशमनं क्रुद्धस्वामिचित्तप्रसादनं षट्कर्माष्टमहासिद्धित्रिकालज्ञानसाधनं परकृत्योपशमनं परचक्रविमर्दनं सङ्ग्रामरङ्गे सर्वेषामिदमेकं जयावहं सर्ववन्ध्यात्मदोषज्ञं गर्भरक्षैककारणं पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदं देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गृहं जहाति श्रीर्यत्रायं पठ्यते स्तवः क्षयकुष्ठप्रमेहार्मो भगन्दरविशोचिकाः गुल्मं प्लीहानमस्सानमतिसारं महोदरं कासं श्वासमुदावर्तं शूलशोकादिसम्भवं शिरोरोगं वमिं हिक्कां गण्डमालामरोचकं वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगं दोषादिसम्भवं सर्वं प्रशमयत्यासु स्तोत्रस्यास्य सकृज्जपात् सकृत्पाठेन संसिद्धिस्त्रिसूत्रपतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये महागणपतिस्तोत्रं सकामः प्रजपन्निदम् इच्छितान् सकलान् भोगानुपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्रब्रह्मसर्वादिसद्मसु कामरूपः कामगतिः कामतो विचरन्निह भुक्त्वा यथेप्सितान् भोगानभीष्टान् सह बन्धुभिः गणेशानुचरो भूत्वा महागणपतिः प्रियः नन्दीश्वरादिसानन्दी नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्रनिर्विशेषं जलालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंस्थितः निरन्तरोदितानन्दे परमानन्दसंविदि विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः यो नाम बिर्गुनेदेतैरर्चयेत् पूजयेन्नरः राजानो वश्यतां यान्ति रिपवो यान्ति दासतां मन्त्रा सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण। जुहुयात् भक्तिसंयुतः। तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः। इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम्। इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकं स्वच्छन्दचारिणाप्येष येनायं धार्यते स्तवः। स रक्ष्यते शिवोद्भूतैर्गणैरध्युष्टकोटिभिः। पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम्। गणं जयो गणपतिर्हेरम्बोधरणीधरः। गणं जयो गणपतिर्हेरम्बोधरणीधरः। महागणपतिर्लक्षप्रदक्षिप्रप्रसादनः। अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः। सुमङ्गलो बीजमाशापूरको वरदः शिवः। काश्यपो नन्दनो वाचा सिद्धो डुण्ढिविनायकः। मोदकैरेभिरत्रैकविंशत्यानामभिः यस्तौति मत्कतमना ममाराधनतत्परः। स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः। इति श्रीगणेशपुराणे उपासनाखण्डे महागणपतिप्रोक्तं श्रीमहागणपतिसहस्रनाम।